हरि ओम। ओम यं मेधां देवगणाः पितरश्चोपासते तया माम् अद्य मेधयाग्ने मेधाविनं कुरु। गुरु ब्रह्मा गुरु विष्णु गुरुरेव महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्री गुरवे नमः। नीलाचल निवासाय नित्याय परमात्मने बलभद्र सुभद्राभ्यां जगन्नाथाय ते नमः। सदाशिवसमारम्भां शङ्कराचार्यमध्यमाम् अस्मदाचार्यपर्यन्तं वन्दे गुरुपरम्पराम्। परम सम्माननीयः व्यासश्री परिवारस्य महामान्याः सदस्याः, संस्कृतस्य कृते दत्तप्राणाः विद्वांसः, महतः आनन्दस्य अयं विषयः यत् अस्माकं व्यासश्री ज्ञानदीपस्य यात्रा अद्यावधि अव्याहता वर्तते। यतो हि विदुषामेव तत्र साक्षात् कृपादृष्टिः शारदाम्बिकायाश्च कृपादृष्टि वर्तते। अद्य अस्माभिः सह संयुक्ताः सन्ति आचार्यः राकेश कुमार दास महोदयः। राकेश कुमार दास महोदयः युवानः शाब्दिकाः वैयाकरणाः, न केवलं वैयाकरणाः, यदि वा वृत्तिः व्याकरणे निबद्धा वर्तते, तथापि साहित्य दर्शन वेद वेदान्तादिषु अपि आचार्याणां गतिः सुविदिता एव। ते भारतस्य प्रसिद्ध साधनापीठे बेलूर मठे शैक्षणिक अनुष्ठाने एव कार्यं कुर्वन्ति। डीम्ड यूनिवर्सिटी इति उच्यते, रामकृष्ण विवेकानंद यूनिवर्सिटी, यत्र प्रायशः बहवः विद्वांसः छात्राः एव पठन्ति। इमे इदानीं तु विभागीय मुख्यत्वेन कार्यं कुर्वन्ति। अस्माकम् अनुरोधं स्वीकृत्य अद्य ते समागताः सन्ति, अस्माभिः संयुक्ताः सन्ति। विषयस्तु एकस्य गंभीरविषयस्य चर्चा भविष्यति। शाक्त अद्वैत परंपरा। अतः स्वयमेव स्वामी पादानां विवेकानंद महोदयानामेव शाक्ते अद्वैतवादस्य महती दृष्टिः आसीत्। अपि च संपूर्ण विश्वे यत्र शाक्त परंपरा प्रचलति तत्र कथम् अद्वैत दृष्टिः विद्यते दार्शनिकरीत्या एव आचार्याः अस्माकं पुरस्तात् उपस्थापयिष्यन्ति। बहु जनाः संस्कृतानुरागिणः एव अस्माभिः संयुक्ताः सन्ति, अतः कालक्षेपं न करिष्यामः। अद्य सत्पथि महोदयाः अन्यत्र कार्ये मग्नाः सन्ति, नाम तत्रापि तेषां व्याख्यानं चलति, अतः ते दूरवाणीं कृतवन्तः। अस्तु, वयं तावत् कार्यक्रमम् अग्रे सारयामः। दुर्गाशरणरथ महोदयाः सन्ति, ते तु वैदिक मंगलाचरणेन एव कार्यस्य विघ्नं दूरीकरिष्यन्ति, तथा प्रशांत कुमार महला महोदय साक्षात् कार्यक्रमम् अग्रे सारयिष्यन्ति। दुर्गाशरणरथ महोदय सम्प्रार्थ्यन्ते, भवन्तः एव वैदिक मंगलवाक्येन अस्माकं कार्यं प्रारम्भयन्तु। दुर्गा दुर्गा नाही भाई ना। अच्छा अच्छा अच्छा, अस्तु। तर्हि अस्माकम् उमाकान्त पण्डा महोदयाः सन्ति वा? अस्तु, तर्हि साक्षात् एव प्रशांत कुमार महला महोदय सम्प्रार्थ्यन्ते, कार्यक्रमं मंगलवाक्येन सह एव अग्रे सारयन्तु। हरिः ओम श्री गुरुभ्यो नमः। ओम विश्वानि देव सविता दुरितानि पराशुभ यद्भद्रं तन्नो आशुभ।
हिरण्यगर्भ समवतताग्रे भूतस्य दातः प्रतिरेक आसीत् सदाधार पृथिवी जामुदेमं कस्मै देवाय हविषा विधेम ओम अग्नेनय सुपथाराये अस्मान् विश्वानि देव वयुनानि विद्वान् जो यो जस्मत् जोराण मेनु भूय शांति नमहुतिं विधेम ओम शांति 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 ओम सर्वेभ्यो नमो नमः। ओ नीलाचल निवासाय नित्याय परमात्मने बलभद्र सुभद्राभ्यां जगन्नाथाय ते नमः। वैमान्यः महर्षि व्यासदेव राष्ट्रीय प्राच्य विद्या गवेषणा केंद्र पक्षतः समायोजितायाः भारतीय ज्ञान परंपरा इति कार्यक्रमस्य सभापतयः अस्माकं समेषां गुरवः प्रातस्मरणीयाः भारतमातुः योग्यपुत्रेषु अन्यतमाः भारतायनं विश्वायनं प्रभृतीनां महाकाव्यानां रचयितारः बहुनां विश्वविद्यालयानां कुलपतिचराः आचार्याः हरेकृष्ण सत्पति महोदयाः जेषाम् आशीर्वादेन जेषाम् अनुप्रेरणया अयं कार्यक्रमः प्रचलति भवन्तः सर्वे जानन्ति। कार्यक्रमस्य प्रारम्भे तेषाम् अत्र अहं स्वागतं करोमि तेषां चरणकमलयोः नतिततिः विनिवेदयामि। पुनश्च अपरे जे भवन्ति अस्माकम् आचार्याः कविकोकिलाः विद्वत्तल्लजाः जेषां कण्ठे साक्षात् सरस्वती निवसति भवन्तः प्रतिरविवासरं शृण्वन्ति अत्र उपस्थितानां समेषां झटित्येव श्लोकान् विरचय्य स्वागतं कुर्वन्ति ते भवन्ति अस्माकं प्रातस्मरणीयाः आचार्याः प्रमोदचन्द्र मिश्र महोदयाः तेषामपि अत्र अहं स्वागतं करोमि तेषां चरणकमलयोः नतिततिः विनिवेदयामि। पुनश्च अस्य कार्यक्रमस्य जे भवन्ति समन्वयकाः छात्राणां कृते दत्तप्राणाः छात्रवत्सलाः कविकोकिलाः विद्वत्तल्लजाः आचार्याः बुद्धेश्वर षडङ्गी महोदयाः ते निरलसभावेन छात्राणां कथम् उपकारः भविष्यति तदर्थं ते कार्यं कुर्वन्ति इति हेतोः कार्यक्रमस्य प्रारम्भे तेषामपि अत्र अहं स्वागतं करोमि। पुनश्च अद्य अस्माकं सभापतयः कार्यान्तरे व्यस्ताः सन्ति इति हेतोः अत्र अनुपस्थिताः सन्ति। मन्ये अस्माकं प्रमोदचन्द्र मिश्र महोदयाः अपि अत्र न दृश्यन्ते तर्हि वयं साक्षात् विषय प्रवेशं कुर्मः। अत्र महदिदं सौभाग्यम् अद्य अस्माकम् आमन्त्रणं स्वीकृत्य जे अत्र आधारपुरुषरूपेण विराजन्ते ते भवन्ति अस्माकं समेषां परिचिताः। पश्चिमबङ्गे बेलूर मठाख्ये स्थाने रामकृष्ण मिशन विवेकानंद शैक्षणिक गवेषणा संस्थानस्य सहाचार्याः संस्कृत दर्शन विभागाध्यक्षाः डॉक्टर राकेश दास महोदयाः भवन्तः यथा इतः पूर्वं श्रुतवन्तः अस्माकं समन्वयक महोदयाः उपस्थापितवन्तः। न केवलं ते वैयाकरणाः अन्येषु विषयेषु अपि विषयान्तरेषु अपि तेषां महती गतिः विद्यते। अतः अद्य अत्र उपस्थिताः सन्ति ते अद्य आलोचयिष्यन्ति शाक्तमते अद्वैत सिद्धान्तः अर्थात् शाक्ताद्वैत मत परिचयः इति विषयम् उदरीकृत्य ते अद्य उपस्थापयिष्यन्ति। मन्ये अत्र जे सर्वे गवेषकाः सन्ति मार्गनिर्देशकाः सन्ति तेषां महान् उपकारः भविष्यति इत्यत्र नास्ति सन्देहस्य लेशः। इति हेतोः अहम् अत्र आधारपुरुषान् डॉक्टर राकेश कुमार दास महोदयान् अत्र अहं स्वागतं करोमि। व्यासश्री परिवार पक्षतः तेषाम् अभिवन्दनं करोमि। इदानीम् अहम् अनुरुन्धे भवन्तः कृपया भवतां विषयं साक्षात् उपस्थापयन्तु। आचार्य सा मे वाग्देवता सन्निवसतु वदने सर्वदा सुप्रसन्ना इंद्रादिदिविषद्वृन्दवन्दिते करुणामयी
तारे ताराधिनाथास्ये त्राहि मां शरणागतम्। समुपस्थितान् आचार्यान् प्रोफेसर बुद्धेश्वर षडंगी महोदयान्, प्रोफेसर प्रशांत कुमार महला महोदयान् एवञ्च अत्र अन्येपि बहवः अत्यन्तं पारङ्गमाः विविधशास्त्रेषु विद्वांसः दृश्यन्ते। तान् सर्वानपि प्रणम्य विशेषतः विजयादशमी उपलक्ष्य विजयादशम्याः प्रणामम् अभिनन्दनानि च सर्वेभ्यः विनिवेद्य मह्यं यः विषयः अस्ति उपस्थापनार्थं तं विषयं यथाशक्ति किञ्चित् वक्तुं प्रयते। तत्र आदौ एव एवं एकां कथाम् उक्त्वा विषयारम्भं करोमि। तत्र किञ्चित् विनोदकथा भवति। कश्चन दन्तरोगवैद्यः, डेंटिस्ट इति वदन्ति, सः अत्यन्तं मेधावी भवति। यदा तत्र वैद्यकीय अध्ययनार्थं परीक्षादिकं जॉइंट एंट्रेंस इत्यादि लिखितं, तस्मै अत्यन्तं श्रेष्ठाः वैद्यकीय शाखायाः ये विषयाः सन्ति तेषाम् अध्ययनार्थमपि तस्य अवकाशः आसीत्। अयं तु दन्तवैद्यः अभवत्, डेंटिस्ट अभवत्। तं विषयमादाय सः अध्ययनादिकं कृतवान्। कदाचित् तस्य मित्रं तं पृच्छति, किं भोः भवता तु सर्जन शल्यचिकित्सकरूपेण वा हार्ट स्पेशलिस्ट रूपेण वा अन्यत्र विविध न्यूरोसर्जन रूपेण वा भवतः अवकाशः आसीत्। भवान् किमर्थं डेंटिस्ट विद्यामेव, दन्तवैद्यकीय विद्यामेव अधीतवान्? सः उक्तवान्, कारणद्वयमस्ति। प्रथमं कारणं किम् इत्युक्ते, पश्यतु, यदि दन्तवैद्यः कश्चन अस्ति तर्हि मध्ये रात्रि कोऽपि तं न आह्वयति। सामान्यतः अन्येषां वैद्यानाम् एषा स्थितिः भवति। मध्ये रात्रि एवम् अत्यन्तं पीडितः कश्चित् अस्ति, तस्य चिकित्सा करणीया इत्यादि आपतति। अतः रात्रिकाले कोऽपि मम निद्राभङ्गं न करिष्यति इति प्रथमं कारणम्। द्वितीयं कारणं किम् इति चेत् तदुतोपि उत्कृष्टमस्ति। सः वदति, पश्यतु, अन्याः याः वैद्यकीयशास्त्रस्य शाखाः सन्ति, तत्र ये चिकित्सकाः भवन्ति, तेषां चिकित्सया कदाचित् कस्यचन रोगिणः मृत्युः सम्भवेत्। हार्ट स्पेशलिस्ट अस्ति, न्यूरोसर्जन अस्ति, तेषां चिकित्सायां त्रुटिः भवतु अथवा तस्य रोगिणः अत्यन्तं दुरवस्था अस्ति चेत् मृत्युः भवति। किन्तु दन्तवैद्यस्य चिकित्सया कस्यचित् मृत्युः न भविष्यति। अतः तत् कथायाः किमर्थम् अत्र प्रसङ्गः इति चेत्, दिनद्वयात् पूर्वमेव एवं रविवासरे कश्चन विषयः उपस्थापनीयः इति निर्देशः प्राप्तः। किं वक्तव्यम् इति, तदपि देवी माहात्म्य परकं किञ्चित् वक्तव्यम् इति यदा आगतं, विचिन्त्य वदतु, इदानीं दिनद्वये किं वा पठिष्यामि, किं वा वदिष्यामि इति चिन्त्यमाने, अस्तु एवं कश्चन विषयः वक्तव्यः, यस्मिन् विषये बहु किमपि विषयादिकं न लभ्यते। जनानां परीक्षास्थानम् अल्पं भवति।
यतः मम तु अध्ययनम् अल्पमेव अस्ति, अतः तादृश एव विषयो भवतु यत्र अध्ययनस्य अवसरः एव न्यूनः इति कृत्वा अयं विषयः मया चिन्तितः। विषयः अस्ति शाक्ताद्वैतमतम्। इदानीम् अत्र द्विधा विमर्शः भवेत्। एकः विमर्शः एवमस्ति, अद्वैतमते शक्तिप्रभावः इति, तद् किञ्चिदिव आचार्यैः आरम्भे उक्तमपि। वस्तुतः अद्वैत शङ्कर भगवत्पादैः यद् अद्वैतं प्रकटितं तत्र शक्तिप्रभावः महान् अस्ति एव। तत्र वयं प्रसिद्धां कथामपि जानीमः। भगवान् भाष्यकारः काश्यां यदा कदाचित् प्रातःकाले स्नानार्थं गतः गङ्गायाः तटे, तत्र सः पश्यति कश्चन काचित् वृद्धा, तस्याः वृद्धायाः पार्श्वे एकः शवः पतितः अस्ति, वृद्धस्य शवः। भगवत्पादाः कथयन्ति, भोः इमं शवं भवती अपसारयतु, यतः शवस्पर्शः अशौचाय कल्पते, अतः मम तत्र गङ्गायां स्नानार्थं गमनस्य यः मार्गः, तस्य मार्गस्य मध्ये एव शवः अस्ति, तस्य स्पर्शं विना गन्तुं न शक्यते। तदा एषा वृद्धा कथयति, पश्यतु भोः, अहं तु वृद्धा अस्मि, अहं कथम् एवं गुरुतरं शवम् अपसारयामि? भवान् इमं शवमेव कथयतु, सः स्वयमेव अपसरेत्। शंकर भगवत्पादाः कथयन्ति, किं भोः, अयं शवः अस्ति, कथं स्वयम् अपसरेत्? तदा सा वृद्धा कथयति, किमर्थं, शवः भवतु वा यत्किमपि भवतु, ब्रह्मैव खलु, सर्वशक्ति समन्वितं ब्रह्म अस्ति, तर्हि किमर्थं न अपसरेत् इति पृच्छति। तदा भगवतः शङ्कराचार्यस्य किमपि तदा एव झटिति ब्लैकआउट इव, वस्तुतः समाधिरेव जातः। यदा पुनः ज्ञानं, बाह्यज्ञानं सम्प्राप्तं, तदा ते पश्यन्ति तत्र शवोऽपि नास्ति, वृद्धापि नास्ति। झटिति तेन स्तोत्रं कृतं, नित्यानन्दकरी वराभयकरी सौन्दर्यरत्नाकरी निर्धूताखिल घोर पावनकरी प्रत्यक्ष माहेश्वरी। एवं रूपेण भगवत्याः काशीपुराधीश्वर्याः अन्नपूर्णायाः स्तोत्रं तेन झटिति रचितं। तेन अवगतं यत् शक्तिः अपि स्वीकरणीया, अन्यथा ब्रह्म जडवत् भविष्यति। तदर्थं साक्षात् भगवती अन्नपूर्णा एव समागत्य तस्मै उपदेशं प्रादात्। अनन्तरकाले वस्तुतः अस्यां परम्परायां, नाम अद्वैत परम्परायां या साधन रीतिः वर्तते, सा साधन रीतिस्तु शक्ति साधन रीतिरेव अस्ति इति वयं पश्यामश्चेत् शाङ्कर भगवत् शङ्कराचार्य प्रतिष्ठितेषु मठेषु भगवत्याः त्रिपुरसुन्दर्याः अथवा राजराजेश्वरी देव्याः एव श्रीविद्यायाः एव आराधनादिकं भवति। श्रीचक्राराधनं प्रतिमठं नाम शाङ्करमठेषु सर्वत्र प्रवर्तते। पुनश्च तैः अनन्तरकाले सौन्दर्यलहरी इति अत्यन्तं प्रसिद्धं स्तोत्रमपि रचितं। तदपि अत्यन्तं दर्शन तत्त्वभूयिष्ठं वर्तते तत् स्तोत्रम्।
अतः भगवच्छंकराचार्य विरचितं यत् विरचितम् इति न भगवच्छंकराचार्येण प्रकटितं यदद्वैत दर्शनम् आविष्कृतं यदद्वैत दर्शनं तत्र तु शक्ति प्रभावः अथवा शाक्त साधनायाः प्रभावः तु महान् वर्तते इत्यत्र संदेहस्य अवसरः नास्ति। अत्यन्तं स्पष्टतया वर्तते, तत्र कोऽपि आक्षेपोऽपि नास्ति वस्तुतः। किन्तु इमं विषयं विचिन्त्य मया शाक्ताद्वैतमतविमर्शः इति शीर्षकं न स्थापितं। वस्तुतः शङ्करभगवत्पादैः आविष्कृतं प्रकटितं यत् अद्वैतमतं तदपेक्षया भिन्नं शाक्ताद्वैत दर्शनमिति वर्तते। वस्तुतः शक्त्याराधनस्य या परंपरा सा अत्यन्तं प्राचीना, शाक्त संप्रदायः इत्युच्यते, शक्त्याराधक संप्रदायः। वयं तु अत्यन्तं प्रसिद्धं वाक्सूक्तं जानीमः एव, अहं रुद्रेभिर्वसुभिश्चराम्यहमादित्यैरुत विश्वदेवैः इत्यादि। केवलं तत्रैव न, अन्यत्र बहुत्र वेदस्य सूक्तेषु देव्याः आराधनं विविध रूपैः दृश्यते। एवञ्च रामायणमपि वयं पश्यामश्चेत् तत्रापि देव्याराधनमस्ति। यद्यपि वाल्मीकीये रामायणे रामेण देव्याः आराधनं क्रियते इति नास्ति, किन्तु देवी भागवत पुराणे रामः शरत्काले नाम यस्मिन् काले एषा दुर्गा पूजा भवति तत्काले दुर्गा देव्याः सिंहवाहिन्याः महिषमर्दिन्याः आराधनं करोति इति देवी भागवत पुराणे वर्तते। किन्तु रामायणेपि देवी पूजाया प्रसंगः कुत्र आगच्छति इति चेत् इन्द्रजित् वर्णन प्रसंगे मेघनादः रावणस्य पुत्रः इन्द्रजित् स तु देव्याः उपासकः आसीत् इति साक्षात् रामायणे उच्यते। महाभारतं पश्यामश्चेत् तत्रापि इदानीं यत् दुर्गा पूजनं यत् भवति तत्र दुर्गा पूजायाम् अत्यन्तं प्रसिद्धम् अंगं भवति। पूजान्ते अर्जुनकृत दुर्गास्तव पाठः। अर्जुनः युद्धकाले दुर्गास्तवं पठित्वा जयं लभते इत्यादि तत्र अस्ति। श्रीमद्भागवत पुराणे वयं पश्यामः तत्र गोप्यः सन्ति, ताः कात्यायनी व्रतम् आचरन्ति। कात्यायनी व्रतम् आचरन्ति किमर्थं? कृष्ण संप्राप्त्यर्थम्। अतः वस्तुतः भगवता शंकराचार्येण तत्रैव अन्नपूर्णा स्तोत्रे एव लिख्यते, मोक्षद्वार कपाट पाटनकरी, मोक्षद्वारस्य कपाटं यः उद्घाटयति। अतः तद्रीत्या शक्त्याराधनं तु गोप्यः अपि शक्त्याराधनं कृत्वा एव कृष्णसंप्राप्तिं साधयन्ति। एवं रूपेण अन्येषु पुराणेषु तु भूरिशः एवं उदाहरणानि वर्तन्ते। तत्र मार्कण्डेय पुराणान्तर्गतं यत् दुर्गा सप्तशती स्तोत्रं देवी महात्म्यं तत्तु सर्वत्र वस्तुतः साधनायाः अंगभूतमेव अस्ति समग्र भारतवर्षे। किन्तु एवं शक्त्याराधनस्य परंपरायां सत्यामपि शक्तिं केन्द्रीकृत्य किंचन दर्शनं कुत्रचित् प्रकाशितम् इति वस्तुतः न दृश्यते। वस्तुतः न दृश्यते इत्यत्र किं तात्पर्यं? नाम इदानीं सर्वे अत्र विद्वांसः गवेषकाः सन्ति, यत् किमपि उच्यते चेत् झटिति रेफरेन्स् पृच्छन्ति। अतः
शाक्तसम्प्रदायः दर्शनं नास्ति इत्यत्र वचनस्य आधारः कः इति चेत् इदानीं भारतवर्षे प्रायः प्रसिद्धानि यानि दर्शनानि सन्ति, तन्त्राणि सन्ति, तेषां सर्वेषामपि प्राचीनानाम् अर्वाचीनानामपि दर्शनानां संग्रहः माधवाचार्यकृत सर्वदर्शनसंग्रहे दृश्यते। तत्र शैवदर्शनानां बहूनां सम्प्रदायानां सह वर्णनं तत्र करोति। नाकुलीश पाशुपतदर्शनादीनाम् एवं प्रत्यभिज्ञादर्शनम् एवं रूपेण बहूनां शैवदर्शनेषु एव बहूनां दर्शनानां विवरणं करोति, किन्तु तत्र शाक्तदर्शनम् इति किमपि न दृश्यते। अतः उच्यते एवं शक्तिं केन्द्रीकृत्य किञ्चन दर्शनं प्रसिद्धम् इति। तत्र उल्लेखः नास्ति इति कृत्वा एव एवम् उच्यते। एवमेव अपरोपि ग्रन्थः अस्ति सर्वसिद्धान्तसंग्रहः इति। अयं ग्रन्थः शङ्करविरचितः अस्ति। वस्तुतः अयं शङ्करः भगवत्पाद आचार्य शङ्करः नास्ति, किन्तु अयमपि प्रसिद्धः एव ग्रन्थः। सर्वदर्शनसंग्रहवन् नास्ति चेदपि अस्य बहुधा प्रचारः अस्ति। सर्वसिद्धान्तसंग्रहग्रन्थेपि शाक्तदर्शनस्य किमपि न दृश्यते। अतएव प्रायः एवं रूपेण शाक्तदर्शनस्य प्रचारस्य अभावात्, दर्शनरूपेण शाक्तमतस्य प्रचार अभावादेव शाक्तं दर्शनमादाय ग्रन्थाः तथा न दृश्यन्ते। यदपि अस्ति तत् किम् अस्ति इति चेत् तन्त्राणि सन्ति, बहूनि तन्त्राणि सन्ति। तन्त्रग्रन्थानां समस्या का इत्युक्ते तन्त्रग्रन्थाः पूर्णतया दर्शनग्रन्थाः इति वक्तुं न शक्यते। तत्र वस्तुतः तत्त्वम् अस्ति, पुनश्च प्रयोगविषयाः एव अधिकरूपेण सन्ति। तन्नाम यं कमपि तन्त्रग्रन्थमादाय वयं यदि पश्यामः तत्र प्रायः पूजा पद्धतिरेव आधिक्येन विवृता दृश्यते। दर्शनभागाः मध्ये मध्ये कुत्रचित् सन्ति चेदपि अल्पाः सन्ति। अतः साक्षात् शाक्तमतमादाय किञ्चन दर्शनं तथा प्राचीनं न दृश्यते इत्येकः विषयः। अर्वाचीनकाले अस्माकं वङ्गप्रान्ते एव अत्यन्तं प्रसिद्धः विशिष्टः कश्चन विद्वान् पञ्चाननतर्करत्नमहोदयः। इमे तर्करत्नपादाः अत्यन्तं पण्डितप्रकाण्डमेव आसीत्। अयं प्रायः सर्वेषामपि पुराणानां वङ्गभाषया अनुवादं कृतवान्। रामायणस्य अनुवादं कृतवान्, महाभारतस्यापि बहुशः अनुवादं कृतवान् बहूनां भागानाम्। अयं महोदयः शक्त्युपासकः आसीत्। अनेन महोदयेन ग्रन्थद्वयं विरचितम्। एकमस्ति शक्तिभाष्यं ब्रह्मसूत्रस्य, अपरमस्ति शक्तिभाष्यं श्रीमद्भगवद्गीतायाः। तत्र प्रस्थानद्वयस्य, तन्नाम सूत्रप्रस्थानस्य स्मृतिप्रस्थानस्य च शाक्तमतमादाय तेन भाष्यं रचितम्। किन्तु तस्य भाष्यस्य अवलोकनेन इदं ज्ञायते यत् तत् वस्तुतः शक्तिविशिष्टाद्वैतम् इव अस्ति। इदानीं
अद्वैतम शक्ति विशिष्टाद्वैतम अथवा शाक्ताद्वैतम शक्ति विशिष्टाद्वैतम इत्यनयोर मध्ये कः भेदः कल्पनीयः तत्र एवं चिन्तनीयमस्ति। वस्तुतः यत् अद्वैतम अद्वैते किमस्ति परमं तत्त्वम् एकमेव तदेव तत्त्वं सस्पन्दम् अस्पन्दं च तदेव क्रियारूपं तदेव अधिष्ठानरूपम्। इत्युक्ते वस्तुतः किमुच्यते शक्ति शक्तिमतोर अभेदः एवं उच्यते चेदपि शक्तिः शक्तिमान् इत्यनयोः पार्थक्येन स्वीकारः अस्ति, किन्तु अद्वैतमते शक्त्यपेक्षया अतिरिक्तः शक्तिमान् नास्ति अथवा शक्तिमद् अतिरिक्ता शक्तिर्नास्ति, ब्रह्मातिरिक्ता शक्तिः नास्ति। एतदपि भगवत शंकर भगवत्पादैः साक्षादेव गीताभाष्ये उक्तं दशमाध्याये इति मन्ये श्लोकं स्मर्यते चेत् वदिष्यामि। श्लोकः तत्र साक्षादेव शंकर भगवत्पादाः कथयन्ति शक्ति शक्तिमतोर अनन्यत्वात् इति। अतः शंकर भगवत्पादानामपि शक्त्यतिरिक्तं ब्रह्म अथवा ब्रह्मातिरिक्ता शक्तिः इति स्वीकृतिः वस्तुतः अस्ति वा न वा इति विचिन्तनीयमस्ति। इत्युक्ते यदधिष्ठानं तदधिष्ठानातिरिक्ता शक्तिर्नास्ति। यदि शैवाद्वैत शिवाद्वैत दर्शनं पश्यामः तत्रापि प्रायः एवमेव विचारः अस्ति, किन्तु तत्र शिवस्य भिन्न भिन्न रूपाणि तस्य भिन्न भिन्न अवस्थाः इत्यादि विषये तत्र वस्तुतः प्रत्यभिज्ञादर्शनं नाकुलीशदर्शनम् इत्येवं रूपेण तत्र भेदाः सन्ति। तस्य पुनः डायमेन्शन्स् बहु अस्ति, अतः तत्र न प्रविशामः। शाक्ताद्वैतमते तु यथा अद्वैतं तथैव स्वीक्रियते, किन्तु तत्र ब्रह्मपदवाच्यता परमसत्यस्य नास्ति, शक्तिपदवाच्यता एव अस्ति। कुत्र भेदः इति चेत् भेदाः अत्यन्तं सूक्ष्माः। वस्तुतः तत्रापि अहं बहुधा न प्रविशामि। एतदर्थं न प्रविशामि यतः तत्र विचारार्थम् आदौ तावत् यत् कथ्यते तस्य कथनस्य किञ्चित् कश्चन आधारः स्यात् खलु। अस्य शाक्ताद्वैतदर्शनस्य वस्तुतः आधारभूतं किमस्ति इति चेत् मया तु मम अध्ययनम् अत्यन्तम् अल्पम् इति भवन्तः सर्वेपि जानन्ति, मूर्ख एव अस्मि अहं। मम अध्ययन प्रसंगे मया द्विधा दृष्टमस्ति। एकमस्ति गोपीनाथ कविराज महोदयस्य तैः सम्पादितः कश्चन ग्रन्थः वर्तते, त्रिपुरारहस्यम् इति ग्रन्थः। त्रिपुरारहस्यं वस्तुतः तन्त्रग्रन्थेषु एव प्रायः अन्तर्भवति। तस्य कोटिं यदि पश्यामः तन्त्रपुराणयोः मिक्स्चर् अस्ति तत्। अच्छा, तत्र ज्ञानखण्डः इति कश्चित् खण्डः वर्तते, माहात्म्यखण्डः ज्ञानखण्डः इत्येवं रूपेण तस्य केचन अध्यायाः सन्ति। तत्र ज्ञानखण्डः इति वर्तते। अयं ज्ञानखण्ड एव वस्तुतः शाक्ताद्वैतमतस्य आधारभूतः ग्रन्थः इति गोपीनाथ कविराज महोदयेन तस्य ग्रन्थस्य नाम तैरेव वस्तुतः अस्य ग्रन्थस्य सम्पादनं कृतं। तत् ग्रन्थस्य भूमिकायां सः अस्मिन् विषये किञ्चित् विस्तरेण विचारयति।
द्वितीयमस्ति कश्चित् अत्यन्तम् अप्रसिद्धः कश्चित् विद्वान् अस्ति, अयमपि दाक्षिणात्यः वर्तते, विश्वामित्रगोत्रीयः भास्कररायः इति। अयं प्रायः तैलङ्गदेशीयः इति मन्यते। तस्य काश्यामेव नृसिंहाध्वरी तस्य गुरुः अस्ति। सोमयाजी आसीत्। अयं महाभागः वरिवस्या रहस्यम् इति कञ्चन ग्रन्थं रचितवान्। अस्मिन् वरिवस्या रहस्ये सः शक्तेः अद्वयायाः शक्तेः प्रतिपादनं करोति। त्रिपुररहस्यम् इति यः ग्रन्थः वर्तते, तस्य ग्रन्थस्य वयं तस्मिन् ग्रन्थे वयम् इमं पश्यामः। वस्तुतः त्रिपुररहस्यम् इति ग्रन्थे भगवत्याः त्रिपुरसुन्दर्याः वर्णनमस्ति। तत्र इदम् आभाणकं प्राप्यते, आभाणकम् अथवा कथानकं प्राप्यते। भगवान् परशुरामः बहुषु विषयेषु अध्ययनादिकं कृत्वा साधनां कृत्वा कदाचित् दत्तात्रेयं भगवन्तं दृष्टवान्। दत्तात्रेयः भगवान् सः महेन्द्रपर्वतस्य निकटे परशुरामाय त्रिपुरसुन्दर्याः माहात्म्यं कथितवान्। कथयित्वा सः उक्तवान्, पश्यतु, अहम् एतन् माहात्म्यं बहुधा वर्णयितुं न समर्थो भवामि। भवान् स्वयमेव देव्याः आराधनं करोतु, पुनश्च तस्य कृते उपासना प्रक्रियादिकं साधना प्रक्रियादिकम् उपदिश्य दत्तात्रेयः परशुरामाय दीक्षां प्रादात्। दीक्षितः सः तत्र अस्मिन् ग्रन्थे वर्तते, त्रिपुररहस्य ग्रन्थे एव वर्तते। श्रीनाथेनाभ्यनुज्ञातस्त्रिपुरासाधनोद्यतः परिक्रम्य गुरुं नत्वा महेन्द्रादिम् उपाययौ। महेन्द्रपर्वतस्य समीपं गत्वा सः तत्र निर्माय वसतिं शुभाम् अतिसुखावहाम् अभूद् उपासनपरो वर्षद्वादशकं तदा 12 वर्षाणि यावत् सः साधनां कृतवान् परशुरामः। किन्तु तदापि तेन त्रिपुरायाः रहस्यं न ज्ञातं। सः पुनः दत्तात्रेयं भगवन्तम् उपसृप्तवान्। तदा दत्तात्रेयः भगवान् तस्य कृते उक्तवान्, किमपि ग्रन्थं प्रायः उक्तवान्, एवं संवर्तेन त्रेतायुगे अवधूतेन संवर्तेन त्रिपुरसुन्दरी देव्याः विषये उपदेशादिकं दत्तं, तं ग्रन्थं दत्तवान्। तं ग्रन्थं परशुरामः पठितवान्। पठित्वा न ज्ञातवान् तस्य रहस्यं। पुनः दत्तात्रेयस्य सकाशं गत्वा सः वदति, पुरा यत् प्राह संवर्तो मया स्वभ्यर्थितपति तन्मया नैव विदितम् अंशेनापि तदाननु। संवर्तस्य सकाशात् यत् श्रुतं तन्मया नैव ज्ञातम् आसीत्। किं न ज्ञातं? देव्याः माहात्म्यमेव उच्यते खलु, किं न ज्ञातम् इति तत्र दर्शनस्य बीजमस्ति। सः परशुरामः दत्तात्रेयस्य कृते प्रश्नं पृच्छति, लोकस्य गतिमेतां तु न जानाम्यपि लेशतः कस्मादिदं समुदितं जगदाडम्बरं महत्। अहम् एतस्य लोकस्य गतिं न जानामि लेशतः,
इदं जगत् कस्मात् समुदितम्, इदं महत् आडंबरमयं जगत् कुतः समुदितं, कुत्र वा गच्छति पुनः, कुत्र संस्थानमृच्छति, अस्थिरं तु प्रपश्यामि सर्वं सर्वत्र किंचन। किं पृच्छते, कस्मात् समुदितं, कुत्र गच्छति, कुत्र संस्थानं प्राप्नोति। साक्षादेव श्रुतिः यत् कथयति तस्यैव अनुकरणमस्ति इदं, यतो वा इमानि भूतानि जायन्ते कस्मादिदं समुदितं, कुत्र संस्थानं रक्षति, केन जातानि जीवन्ति, कुत्र वा गच्छति, यत् प्रयन्त्यभिसंविशन्ति इति या श्रुतिः वर्तते तस्याः एव अत्रैव वस्तुतः अस्य ग्रन्थस्य दर्शनत्वं प्रतिपादितं भवति। ततः परं भगवता दत्तात्रेयेण परशुरामस्य कृते पूरिशः एतद् दर्शनविषये प्रतिपादनं क्रियमाणमस्ति। तत्र दत्तात्रेयः भगवान् आदौ वदति एषा विद्या वस्तुतः कुतः आरब्धा, अस्या विद्यायाः मूलं कुत्र, तत्र उच्यते एषा विद्या वस्तुतः सुमेधा इति कश्चन ऋषिः आसीत्। न एतद् अन्यथा उक्तं। वस्तुतः परशुरामः दत्तात्रेयस्य सकाशात् उपदेशं प्राप्य पुनः साधनां कृत्वा त्रिपुरायाः रहस्यं ज्ञातवान्। ततः परं परशुरामस्य कश्चन शिष्यः अभवत्, तस्य नाम अस्ति सुमेधा। सुमेधसः कृते उपदेशः भगवता परशुरामेण कृतः। परशुराम सुमेधा पुनः नारदस्य कृते इमां विद्यां प्रदत्तवान्। एवं ततः अग्रे के अस्यां परंपरायां तत्र गुरवः सन्ति, अथवा गुरुशिष्य परंपरा कुत्र कुत्र के गुरुशिष्य परंपरायाम् अस्मिन् दर्शने के सन्ति इति विषये तत्रैव त्रिपुरा रहस्य ग्रन्थे एव उच्यते। दुर्वासाः, अगस्त्यः, लोपामुद्रा, अनसूया एते सर्वेपि त्रिपुरा रहस्य संप्रदाये अथवा त्रिपुरसुन्दर्याः महात्म्य संप्रदाये अथवा अस्मिन् संप्रदाये शाक्ताद्वैत संप्रदाये एते वर्तन्ते। किमर्थम् इदं तत्र अद्वैतम् इति कथम् उच्यते? तत्रैव त्रिपुरा रहस्य ग्रन्थे एकः श्लोकः अस्ति। त्रिपुरानन्त शक्त्यैक्य स्वरूपिणी सर्वसाक्षिणी सा चितिः सर्वतः पूर्णा परिच्छेद विवर्जनात्। वस्तुतः ब्रह्मणः अभिन्नत्व प्रतिपादने का युक्तिः अद्वैतिभिः आश्रियते? अत्र केचन अत्यन्तं परिनिष्ठिताः अद्वैतिनः दृश्यन्ते, अतः तेषां पुरस्तात् एतादृशवचनमपि साहसं भवति। तथापि अद्वैत नाम अद्वयत्वं नाम ब्रह्मणः कथं प्रतिपाद्यते इत्युक्ते परिच्छेद विवर्जनमेव। त्रिविध परिच्छेदाः यत्र न सन्ति। सजातीय विजातीय स्वगत परिच्छेदहीनता। अत्रापि त्रिपुरायाः परिच्छेद विवर्जनत्वम् उच्यते। सा चितिः सर्वतः पूर्णा परिच्छेद विवर्जनात्। वदति ईश्वरो हि जगज्जाल प्रलयोत्पादकृत् भवेत्। ईश्वरः जगतः प्रलय उत्पादकृत् भवेत्। स विष्णु स शिवो धाता स सूर्यः सोम एव च स एव सर्वथा सर्वः सर्वैरपि निरूपितः। न शिवो नापि विष्णुर्वा न धाता नान्य एव च। वस्तुतः अन्यत्र तंत्रादि ग्रंथेषु किं दृश्यते? सर्वदा शक्तिः भैरव सहितः विराजते।
अत्रैव केवलं साक्षात् त्रिपुरा रहस्य ग्रन्थे उच्यते। अत्र वस्तुतः सा एव विविध रूपेण आत्मानं प्रकटय्य विष्णु शिव धात्रादि रूपेण प्रकटय्य जगतः प्रकाशं करोति। कथं वदति जगत्कर्ता एषा जगत् सृजति। कथं पूर्ण स्वातंत्र्य योगतः अनपेक्ष्यैव यत्किंचित् सृजत्यविकलं जगत्। तथा धत्तेनेक रूपं भक्त चिंतामणि स्वयं अतश्चेतन एवेशस्तद्देहस्याच्चितिः परा तस्याः देव्याः शरीरं किमिति चेत् चितिरेव ज्ञानात्मिका एव। ब्रह्मणोऽपि ज्ञानात्मकत्वमेव श्रुतौ प्रतिपाद्यते। सत्यं ज्ञानम् अनन्तं ब्रह्म। चितिरेव महासत्ता सम्राज्ञी परमेश्वरी त्रिपुरा भासते यस्याम् अविभिन्नं विभिन्नवत् आदर्श नगर प्रख्यं जगदेतच्चराचरम्। त्रिपुरा एव चितिरूपेण महासत्तारूपेण विराजते। तस्यामेव अविभिन्नं विभिन्नवत् तस्याः अनतिरिक्तमपि तस्याः भिन्नवत् जगत् भासते। कथम् आदर्श नगर प्रख्यम्। आदर्शः इत्युक्ते दर्पणः, मिरर्। तत्र यथा नगरं दृश्यते तद्वत् एतत् जगच्चराचरं दृश्यते, किन्तु वस्तुतः तस्मात् अथवा तस्याः त्रिपुरायाः भिन्नमिदं जगन्नास्ति। इदमेव भगवत्पादैः शंकराचार्यैरपि उच्यते। विश्वं दर्पण दृश्यमान नगरी तुल्यं निजान्तर्गतं पश्यन्नात्मनि मायया बहिर्वोद्भूतं यथा निद्रया यः साक्षात् कुरुते प्रबोध समये स्वात्मानमेवाद्वयं तस्मै श्री गुरुमूर्तये नमः। इदं श्री दक्षिणान्तये। एवं च आदर्श नगर प्रख्यम जगदेतच्चराचरम तस्याम इदं सर्वं जगत् भासते। सा च त्रिपुरा इति अस्माभिरुच्यते। सा च का इति चेत् चितिरेव। चितिरेव महासत्ता सम्राज्ञी परमेश्वरी इति उच्यते। अतः समयोपि अल्पः एव अस्ति। बहुकालात् मया उच्यमानमेव अस्ति। बहुधा विस्तरेण अस्मिन् विषये वाचः प्रसारणस्य सामर्थ्यं ममापि नास्ति। यतः अस्य विषयस्य अध्ययनं मया इदानीं क्रियमाणम् अस्ति। अतः अत्यन्तं बहु प्रसिद्धोऽयं विषयो नास्ति। पुनश्च वस्तुतः वरिवस्या रहस्यमिति भास्कररायेण यः ग्रन्थः रचितः सोऽपि ग्रन्थः अल्पशः मया दृष्टः। तत्रापि बहवः विशिष्टाः विषयाः सन्ति। विशेषतः तत्र बहुत्र भास्कररायपादैः भगवत्पादानां शंकराचार्याणामपि साक्षात् वचनानि आदाय शक्तेः महात्म्यं प्रतिपादयति। शक्तिरेव शक्त्यात् शक्त्यतिरिक्तं ब्रह्म नास्ति इत्येव प्रवर्तयति। तत्र सः एकं विशिष्टं श्लोकम् उदाहरति भगवत्पादानां। स च श्लोकः आनन्दलहर्यां वर्तते। मनस्त्वं व्योमत्वं मनस्त्वं व्योमत्वं मरुदसि मरुत्सारथिरसि त्वमापस्त्वं भूमिस्त्वयि परिणतायां नहि परम्
इति। भगवत्पादाः शङ्करभगवत्पादाः वस्तुतः वयं जानीमः अद्वैतिनः तावत् विवर्तवादिनः भवन्ति, किन्तु अस्मिन् श्लोके त्वयि परिणतायाम् इति उक्त्वा वस्तुतः परिणामवादोऽपि अत्र कथञ्चित् स्वीकृतः वर्तते। तत्र पुनः विचारस्य बहुधा विचारस्य प्रसङ्गस्तु वर्तते, अवकाशोऽपि वर्तते, किन्तु मया अयं विषयः उच्यते अस्मिन् विषये इतोपि विचारः भवितुम् अर्हति इति। तर्हि विवर्तवादं ये व्याचक्षते अद्वैतिनः भगवत्पादाः तैरेव त्वयि परिणतायाम् इत्यत्र यः परिणामवादोऽपि स्वीकृतः तस्य कथं समन्वयः कर्तव्यः इत्यादि विषयाः अपि अत्र विचारितमस्ति अस्मिन् वरिवस्यारहस्य ग्रन्थे। अयमपि ग्रन्थः मया पूर्णशः न अधीता, वस्तुतः केवलं किञ्चिदिव तस्य इतस्ततः अवलोकनं कृतमस्ति। अत्र उपस्थापनस्य तात्पर्यमस्ति अत्र बहवः तादृशाः गवेषकाः विद्वांसः सन्ति अस्यां परिषदि, तेषां पुरस्ताद् एतादृशस्य कस्यचन विषयस्य उपस्थापनं क्रियते चेत् अग्रे अस्मिन्नपि विषये बहुभिः अध्ययनादिकं कदाचित् यदि क्रियेत अयं कश्चन विषयः यः तथा विदुषां पुरस्तात् न उपस्थितः, किन्तु वस्तुतः गोपीनाथ कविराज महोदय सदृशेन साधकेन विदुषा अयं विषयः चर्चितः अस्ति। तथापि ततः परं त्रिपुरा रहस्यमिति वस्तुतः इदानीं त्रिपुरा रहस्यमिति ग्रन्थोऽपि अत्यन्तं सुलभः नास्ति। अद्यत्वे पीडीएफ इत्यादि लभ्यते आर्काइव इत्यादि स्थानेभ्यः, अतः अस्माभिः कथञ्चित् तत् प्राप्तुं शक्यते, किन्तु ग्रन्थरूपेण तस्य प्रकाशनमपि प्रायः इदानीं न भवति इति भाति। किन्तु अयं विषयः वस्तुतः अध्ययनयोग्यः वर्तते। विदुषाम् अत्र प्रवृत्तिरपि वस्तुतः अपेक्षिता अस्ति। एतदर्थं मया इदम् उपस्थापितं, यद्यपि अहम् अवगच्छामि यद् अत्र मम यद् उपस्थापनम् अस्ति तत्र वस्तुतः तद् अत्यन्तम् उत्कृष्टमपि नास्ति, किन्तु कश्चित् विषयः एवं रूपेण मम दृक्पथम् आयातः। बहूनां विदुषां मुखादयं विषयः न श्रुतोऽपि, अतः अस्मिन् विषये अग्रे विशेषतः इमं ग्रन्थद्वयम् आदाय कदाचित् अध्ययनं गवेषणं च यदि स्यात्, त्रिपुरा रहस्यं पुनश्च वरिवस्या रहस्यं, तर्हि एक नवीन संप्रदायस्य अथवा प्राचीन संप्रदाय एव, किन्तु सम्प्रति अत्यन्तं विचारे विमर्शे नास्ति तादृशस्य कस्यचन संप्रदायस्य दर्शनस्य विषये अस्माभिः इतोपि किञ्चित् प्रकाशः उपस्थापयितुं शक्यते। एतदर्थम् अयं विषयः उपस्थापितः। एतावत्पर्यन्तमपि मादृशस्य बालिशस्य वचनं श्रुतवद्भ्यः भवद्भ्यः सर्वेभ्यः कृतज्ञतां प्रणामाञ्च विनिवेद्य, यदि किञ्चित् त्रुटितं स्यात्, काचित् त्रुटिः कृता स्यात्, तदर्थं क्षमां प्रार्थयित्वा क्षमां प्रार्थ्य भगवत्याः नमस्कारं कृत्वा अत्रैव विरमामि। अस्तु, बहु शोभनः विषयः। वस्तुतः एकस्याः नवीनपरम्परायाः अथवा दार्शनिकसिद्धान्तस्य उपस्थापनम् आचार्यैः कृतम्। गोपीनाथ कविराज महोदयानां पुनश्च तत्र भास्कर राय महोदयानां त्रिपुरा रहस्यम्
परिवर्ति रहस्यमिति ग्रन्थद्वय मूढरीकृत्य पुनश्च तत्र मध्ये मध्ये सौन्दर्यलहरी ग्रन्थस्य उदाहरणमपि उपस्थाप्य अद्वैतीनां विवर्तवादात् परिणामवादं यावत् गमनं कथं भवति तदपि उपस्थाप्य अस्माकं सर्वेषां कृते गवेषकाणां विशेषतः गवेषकाणां कृते एव कश्चन मार्गः आचार्यैः अत्र प्रदर्शितः। ये गवेषकाः सन्ति युवानः गवेषकाः तत्र तु PhD इत्यादिकम् अपि कर्तुं शक्नुवन्ति। अन्ये अपि ये अस्माकं वरिष्ठाः विद्वांसः सन्ति तत्र रहस्यं किमस्ति वस्तुतः इतः पूर्वं यथा पाशुपत दर्शनस्य लोपः प्रायः लुप्तप्राय दर्शनमिति उच्यते तथैव इदमपि आदौ आसीत्। इदानीं प्रायशः चर्चा अभावात् लुप्तप्राय दर्शनं भवति। वस्तुतः शंकराचार्यस्य सौन्दर्यलहरी ग्रंथ पठनानन्तरं यः कोऽपि अद्य यस्य विषयस्य चर्चा चलति स झटित्येव तत्रैव गच्छेत्। यतोहि शक्तिमतिरिच्य न किमपि नास्ति स्वयमेव शक्ति विवर्तवादस्य प्रतीकभूता इति शंकराचार्य स्पष्टतया एव तत्र वदति। भवतु नाम सर्वत्रैव इदं सर्वं ब्रह्म तथापि सबेपि शक्तिरस्ति मातृशक्ति स्वयमेव उपदिशति यत् आदौ उपस्थापितं तत्तु गवेषणयोग्यम्। अस्तु आचार्याणां कृते यथा इदानीं तु दशहरा पर्व प्रचलति अतः अस्मिन् अवसरे एकस्याः भगवत्याः महासरस्वत्याः उपस्थापनम् आचार्यैः कृतम्। एतदर्थं व्यासश्री परिवारपक्षतः एव आचार्याणां कृते कृतज्ञतां ज्ञापयामः। अनेनैव प्रकारेण नवीनविषयाणाम् उपस्थापनं ते कुर्वन्तु। यदि वा दिनद्वयात् पूर्वमेव अस्माभिः आचार्याः प्रार्थितः तथापि अस्माकं वार्किडी महोदयः वदन्ति सदा सर्वदा अध्ययनं प्रचलति। कदाचित् अध्ययनं परीक्षणार्थं वा कुत्रचित् भाषणप्रदानार्थं न भवतु। अध्ययनं चलतु चलतु चलतु। उपस्थापनं विषयस्य उपस्थापनं भवतु परीक्षा भवतु that is an accident. If somebody asks you then you do it. Otherwise you continue your process. अतएव यद्वा भवतु नवीन विषयस्य उपस्थापनं तेन वयम् अत्यन्त आनन्दिताः। वस्तुतः अस्ति नवीनतया दिक् उद्घाटिता। कदाचित् मयापि तथैव चिन्तितं यत् अद्वैतवेदान्तः झटित्येव विषयस्य दर्शनानन्तरं मम मनसि समागता यत् वस्तुतः सौन्दर्यलहरी रचनानन्तरं भगवान् शङ्कराचार्यः शाक्तः अथवा अद्वैत वादस्य एव विशिष्टदर्शकः तत्र सन्देहो भवति। सौन्दर्यलहरी ग्रन्थस्य अध्ययनं सर्वेषां कृते अपेक्षते एव। अतः आचार्य राधावल्लभ त्रिपाठी महोदय कदाचित् अस्माकं कोर्स् सिलेबस् मध्ये अपि ग्रन्थोऽयं स्थापितः। परवर्तिनि पर्याये तत् निष्कासितः कथं न जाने। मन्ये ततोपि अधिकाः विद्वांसः समागताः सन्ति। किन्तु सौन्दर्यलहरी ग्रन्थस्य अध्ययनम् अवश्यमेव सर्वैः कर्तव्यं। तेन अनेनैव प्रकारेण नवीनविषयाणाम् एव उद्घाटनं भवति। अस्तु ये आचार्याः अत्र प्रायः उपस्थिताः विवेक प्रमुखाः सन्ति युवान् विद्वांसः वेदान्तिनः। अतः तेषां प्रति दिस् इस् ए चैलेंज। एतादृशं चैलेंज अवश्यमेव ते स्वीकुर्वन्तु। तस्य उपरि विचारं कुर्वन्तु गवेषणं कुर्वन्तु। प्रायशः अहं पश्यामि भारतवर्षस्य सर्वेषु राज्येषु एव अत्र विद्वांसः वर्तन्ते। सर्वेषां कृते एव मार्गः परिष्कृतः। अनेन मार्गेण अपि वयम् अस्माकं गवेषणम् अग्रे सारयितुं समर्थाः। अस्तु तर्हि इदानीं सर्वेषां कृते अहं तु धन्यवादं व्याहरामि। मन्ये प्रशान्त महला महोदयः अस्तु महोदय सम्प्रार्थ्यन्ते। भवन्तः इदानीम् एव शान्तिमन्त्रम् उपस्थापयन्तु।
हरिः ओम्। ओम भद्रं कर्णेभिः शृणुयाम देवा भद्रं पश्येमाक्षवीर्यजत्रः स्थिरैरङ्गैः सष्टुवान् सस्तनुभिः यसेमहि देवहितं जदायुः। ओम देहो शांति अंतरिक्षं शांति पृथिवी शांति रापः शांति ओषधय शांति वनस्पतय शांति विश्वे देवा शांति ब्रह्म शांति सर्वं शांति शांतिरेव शांति सामा शांतिरेधि। ओम शांति शांति शांति। ओम सर्वेभ्यो नमो नमः। सर्वे अनम्यूट कुर्वन्तु विश्व कल्याणार्थं प्रार्थनां करिष्यामः। सर्वे भवन्तु सुखिनः भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत्। ॐ शान्तिः शान्तिः। सर्वेभ्यो नमो नमः। जयतु अनुसंधानम जयतु व्यासाय सर्वेभ्यो नमो नमः। धन्यवादाः। सर्वेभ्यो नमो नमः। पुनश्च अहं राकेश दास महोदयेभ्यः धन्यवादं ज्ञापयामि यतो हि एतादृशस्य नवीनत्वस्य उद्घाटनं कृतम्। अस्यैव आविष्कारः आचार्यैः कृतः। तस्य विषयस्य उपरि ये युवानः विद्वांसः सन्ति स्वप्नं भविष्यन्तम् अग्रेसारयन्। धन्यवादाः। सर्वेभ्यो नमो नमः। सर्वेभ्यो नमो नमः।